महाशीतलाष्टकस्तोत्रम्। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः। शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ऋष्यादिन्यासः। श्रीमहादेव ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्रीशीतला देवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे। भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तित विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषत्वा माहुर्जीवनैषधम्। शीतले तनुजां रोगा नृणां हरसि दुःस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं। न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्दभस्रचैव खरो वैशाखनन्दनः शीतलावाहंस्र चैव दुर्वाकन्दनृकिन्तनः।
एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते। शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ऋष्यादिन्यासः। श्रीमहादेव ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला देवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तित विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषत्वा माहुर्जीवनैषधम्। शीतले तनुजां रोगा नृणां हरसि दुःस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं। न मन्त्रानौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत्। शीतले त्वं जगन्माता
शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्दभस्र चैव खरो वैशाखनन्दनः शीतलावाहंस्र चैव दुर्वाकन्दनृकिन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्टुप् छन्दः शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः रेस्यादिन्यासः श्रीमहादेवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला देवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम् ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतला देवी प्रीतये समर्पयामि नमः ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्यनिवर्तित विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषत्वा माहुर्जीवनैषधं शीतले तनुजां रोगा नृणां हरसि दुस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा
विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्दभस्र चैव खरो वैशाखनन्दनः शीतलावाहंस्र चैव दुर्वाकन्दनृकिन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते। शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्टुप्-छन्दः शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ऋष्यादिन्यासः। श्रीमहादेवऋषये नमः शिरसि अनुष्टुप्-छन्दसे नमः मुखे। श्रीशीतलादेवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानीशक्तये नमः पादयो। सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतलादेवी प्रीतये समर्पयामि नमः। ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तित विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषत्वा माहुर्जीवनैषधम्। शीतले तनुजां रोगा नृणां हरसि दुःस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं। न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं
नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्दभस्र चैव खरो वैशाखनन्दनः शीतलावाहंस्र चैव दुर्वाकन्दनृकिन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते। शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः ॐ अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्टुप् छन्दः शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ऋष्यादिन्यासः श्रीमहादेवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला देवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ हम् आकाशतत्त्वात्मकं पुष्पं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तित विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूषत्वा माहुर्जीवनैषधम्। शीतले तनुजां रोगा नृणां हरसि दुस्यजान् विस्फोटकविदीर्णानां
त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्य त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्दभस्र चैव खरो वैशाखनन्दनः शीतलावाहंस्र चैव दुर्वाकन्दनृकिन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः ॐ अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्टुप् छन्दः शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः रेस्यादिन्यासः श्रीमहादेवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतलादेवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम् ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतलादेवी प्रीतये समर्पयामि नमः ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्यनिवर्तित विस्फोटकभयं महत् शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यस त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं
गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूसत्वा माहुर्जीवनैषधं शीतले तनुजां रोगा नृणां हरसि दुस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्दभस्रचैव खरो वैशाखनन्दनः शीतलावाहंस्रचैव दुर्वाकन्दनृकिन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीगणेशाय नमः। विनियोगः ॐ अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्टुप् शीतली देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः ऋष्यादिना सह श्रीमहादेवऋषये नमः शिरसि अनुष्टुप् नमः मुखे श्रीशीतला देवतायै नमः हृदि लक्ष्मीबीजाय नमः गुहे भवानी शक्तये नमः पादयो सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानं ध्यायामि शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकाम् ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ हम् आकाशतत्त्वात्मकं पुष्पं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ वं जलतत्त्वात्मकं नैवेद्यं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीशीतला देवी प्रीतये समर्पयामि नमः। ॐ ह्रीं श्रीं शीतलायै नमः। ईश्वरुवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तित विस्फोटकभयं महत्
शीतले शीतले चेति यो ब्रूयाद्दारपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पूसत्वा माहुर्जीवनैषधम् शीतले तनुजां रोगा नृणां हरसि दुस्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रा नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवताम्। फलश्रुतिः मृणालतन्तुं सदृशीं नाभिर्मध्यसंस्थितां यस्त्वां सञ्चिन्तये देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितः उपसर्गविनाशाय परं स्वसत्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासभोगर्दभस्रचैव खरो वैशाखनन्दनः शीतलावाहंस्रचैव दुर्वाकन्दनृकिन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुङ्गन जायते शीतला अष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीस्कन्दपुराणे शीतलाष्टकं स्तोत्रं सम्पूर्णम्।